सः अध्ययनं कुर्वन् प्रियः छात्रमित्रः च अतः मम विषयः दिनविशेषः अस्ति। महाकवि कालिदासः संस्कृतभाषायाः श्रेष्ठः कवि अस्ति। सः नाटककार, महाकाव्य प्रणेता, गीतिकाव्यकर्ता अर्थात् खण्डकाव्यकर्ता च आसीत्। तस्य प्रमुखाः ग्रन्थाः सन्ति यथा त्रीणि नाटकानि मालविकाग्निमित्रं, विक्रमोर्वशीयम्, अभिज्ञानशाकुन्तलं च। महाकाव्यद्वयं रघुवंशं कुमारसम्भवं च, गीतिकाव्यद्वयं मेघदूतं ऋतुसंहारः च। कालिदासस्य लोकप्रियतायाः कारणं तस्य प्रसादगुणयुक्तलीलिताशैली अस्ति। कालिदासस्य प्रकृतिः अतीव रमणीयम् अस्ति। चरित्रचित्रणे कालिदासः अतीव पटुः अस्ति। कालिदासस्य महाराज विक्रमादित्यस्य महासभाकविः अस्ति। अनुमीयते यलस्य जन्मभूमिः उज्जयिनी आसीत्। मेघदूते उज्जयिन्याः भव्यवर्णनं विद्यते। कालिदासस्य कृतिषु कृत्रिमतायाः अभावः अस्ति। कालिदासस्य साहित्ये काव्यसौन्दर्यरसः निरूपणं च सर्वत्र दृश्यते। तस्य सूक्तयः सुधासिताः चेतोहराः सन्ति। कालिदासस्य उपमा प्रयोगः अपूर्वः अतः असाध्युते उपमा कालिदासस्य अस्ति। धन्यवाद। अथ जन्मदिनं जीवने आशीर्वाद लभ्यते वडिल्यभ्य, सहयोग प्राप्यते लघुभ्य, प्रशंसा लभ्यते संसारात्, प्रेम च प्राप्यते अवेव मम प्रार्थना। अत्र अद्य छात्रस्य छात्र्य जन्मदिनं दिवसः अस्ति। सः मञ्चम् आगच्छतु। अद्य यत्री भगिन्याः जन्मदिनम्। ત્યારબાદ બક્ષિસ સંસ્કૃતિ છે।